सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिदानवदर्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छयावत्सु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृतसर्वरक्षः यच्चक्रशङ्खं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नम इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिदानवदर्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छयावत्सु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृतसर्वरक्षः यच्चक्रशङ्खं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नम इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिदानवदर्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति
वने रणे शत्रुजलाग्निमध्ये यदृच्छया पत्तु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृत सर्वरक्षः यच्चक्रशङ्कं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नमः इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिदानवदत्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया पत्तु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृत सर्वरक्षः यच्चक्रशङ्कं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नमः इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिदानवदत्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया पत्तु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृत सर्वरक्षः यच्चक्रशङ्कं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नमः इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिदानवदत्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं
वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया बद्धु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृतसर्वरक्षः यच्चक्रशङ्कं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नमः इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिगानवदर्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया बद्धु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृतसर्वरक्षः यच्चक्रशङ्कं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नमः इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिगानवदर्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया बद्धु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृतसर्वरक्षः यच्चक्रशङ्कं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नमः इति
सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिदानवदर्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया बद्धु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृतसर्वरक्षः यच्चक्रशङ्खं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नम इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिदानवदर्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया बद्धु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृतसर्वरक्षः यच्चक्रशङ्खं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नम इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिदानवदर्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति
वने रणे शत्रुजलाग्निमध्ये यदृच्छया बद्धु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृत सर्वरक्षः यच्चक्रशङ्कं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नमः इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिदानवदत्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिवृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवश्यैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया बद्धु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृत सर्वरक्षः यच्चक्रशङ्कं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नमः इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिदानवदत्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिवृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवश्यैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया बद्धु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृत सर्वरक्षः यच्चक्रशङ्कं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नमः इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिदानवदत्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं
वैकुण्ठवामाग्रकराभिवृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया पत्तु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृत सर्वरक्षः यच्चक्रशङ्कं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नमः इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिदानवदत्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिवृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया पत्तु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृत सर्वरक्षः यच्चक्रशङ्कं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नमः इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिदानवदत्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिवृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया पत्तु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृत सर्वरक्षः यच्चक्रशङ्कं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नमः इति
सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिगानवदत्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया बद्धु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृतसर्वरक्षः यच्चक्रशङ्खं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नमः इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिगानवदत्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया बद्धु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृतसर्वरक्षः यच्चक्रशङ्खं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नमः इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिगानवदत्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां
स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया वत्सु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृत सर्वरक्षः यच्चक्रशङ्कं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नम इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिदानवदर्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया वत्सु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृत सर्वरक्षः यच्चक्रशङ्कं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नम इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिदानवदर्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया वत्सु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृत सर्वरक्षः यच्चक्रशङ्कं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नम इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिदानवदर्पहन्त तं पाञ्चजन्यं
पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया वत्सु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृतसर्वरक्षः यच्चक्रशङ्कं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नमः इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिदानवदत्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया वत्सु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृतसर्वरक्षः यच्चक्रशङ्कं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नमः इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिदानवदत्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया वत्सु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृतसर्वरक्षः यच्चक्रशङ्कं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु
वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नमः इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिदानवदत्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया वत्सु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृतसर्वरक्षः यच्चक्रशङ्खं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नमः इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिदानवदत्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया वत्सु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृतसर्वरक्षः यच्चक्रशङ्खं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नमः इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिदानवदत्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षैः शाङ्गं सदाहं शरणं प्रपद्ये
प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया वत्सु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृतसर्वरक्षः यच्चक्रशङ्कं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नम इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिदानवदत्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवश्यैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया वत्सु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृतसर्वरक्षः यच्चक्रशङ्कं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नम इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिदानवदत्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवश्यैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया वत्सु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृतसर्वरक्षः यच्चक्रशङ्कं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नम इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिदानवदत्पहन्त
तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवश्यैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया वत्सु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृतसर्वरक्षः यच्चक्रशङ्कं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नम इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिदानवदर्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवश्यैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया वत्सु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृतसर्वरक्षः यच्चक्रशङ्कं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नम इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिदानवदर्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवश्यैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया वत्सु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृतसर्वरक्षः यच्चक्रशङ्कं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले
अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नमः इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिदानवदत्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिवृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया पत्सु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृतसर्वरक्षः यच्चक्रशङ्कं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ नमः इति सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिदानवदत्पहन्त तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिवृष्टां गदां सदाहं शरणं प्रपद्ये रक्षोऽसुराणां कठिनोग्रकण्ठच्छेदक्षरक्षोणितदिग्धधारं तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये यज्ज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षैः शाङ्गं सदाहं शरणं प्रपद्ये इमं हरे पञ्चमहायुधानां स्तवं पठेद्योनुदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृच्छया पत्सु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृतसर्वरक्षः यच्चक्रशङ्कं गदखड्गशाङ्गिणं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये जले रक्षतु वाराः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः श्री सर्वतः पातु केशव ॐ